ॐ पितृभ्यो नमः। ॐ अत्रिगोत्रपितृभ्यो नमः। ॐ भारद्वाजगोत्रपितृभ्यो नमः। ॐ गौतमगोत्रपितृभ्यो नमः। ॐ जमदग्निगोत्रपितृभ्यो नमः। ॐ वसिष्ठगोत्रपितृभ्यो नमः। ॐ कश्यपगोत्रपितृभ्यो नमः। ॐ विश्वामित्रगोत्रपितृभ्यो नमः। ॐ अङ्गीरसगोत्रपितृभ्यो नमः। ॐ भृगुगोत्रपितृभ्यो नमः। ॐ पुलस्तिगोत्रपितृभ्यो नमः। ॐ पुलह गोत्रपितृभ्यो नमः। ॐ क्रतुगोत्रपितृभ्यो नमः। ॐ वसिष्ठगोत्रपितृभ्यो नमः। ॐ मरीचिगोत्रपितृभ्यो नमः। ॐ नारदगोत्रपितृभ्यो नमः। ॐ देवर्षिगोत्रपितृभ्यो नमः। ॐ ब्रह्मर्षिगोत्रपितृभ्यो नमः। ॐ राजर्षिगोत्रपितृभ्यो नमः। ॐ पितृदेवताभ्यो नमः। ॐ स्वधापितृभ्यो नमः। ॐ स्वाहा पितृभ्यो नमः। ॐ नमो भगवते वासुदेवाय पितृभ्यो नमः। ॐ नारायण पितृभ्यो नमः। ॐ गोविन्दाय पितृभ्यो नमः। ॐ विष्णवे पितृभ्यो नमः। ॐ मधुसूदनाय पितृभ्यो नमः। ॐ त्रिविक्रमाय पितृभ्यो नमः। ॐ वामनाय पितृभ्यो नमः। ॐ श्रीधराय पितृभ्यो नमः। ॐ ऋषिकेशाय पितृभ्यो नमः। ॐ पद्मनाभाय पितृभ्यो नमः। ॐ दामोदराय पितृभ्यो नमः। ॐ संकर्षणाय पितृभ्यो नमः। ॐ वासुदेवाय पितृभ्यो नमः। ॐ प्रद्युम्नाय पितृभ्यो नमः। ॐ अनिरुद्धाय पितृभ्यो नमः। ॐ पुरुषोत्तमाय पितृभ्यो नमः। ॐ अधोक्षजाय पितृभ्यो नमः। ॐ नारसिंहाय पितृभ्यो नमः। ॐ अच्युताय पितृभ्यो नमः। ॐ जनार्दनाय पितृभ्यो नमः। ॐ उपेन्द्राय पितृभ्यो नमः। ॐ हराय पितृभ्यो नमः। ॐ कृष्णाय पितृभ्यो नमः। ॐ रामाय पितृभ्यो नमः। ॐ हनुमते पितृभ्यो नमः। ॐ गणेशाय पितृभ्यो नमः। ॐ कार्तिकेयाय पितृभ्यो नमः। ॐ दुर्गायै पितृभ्यो नमः। ॐ सरस्वत्यै पितृभ्यो नमः। ॐ लक्ष्म्यै पितृभ्यो नमः। ॐ कालीयै पितृभ्यो नमः। ॐ अन्नपूर्णादेव्यै पितृभ्यो नमः। ॐ गायत्रीदेव्यै पितृभ्यो नमः। ॐ सावित्र्यै पितृभ्यो नमः। ॐ राधादेव्यै पितृभ्यो नमः। ॐ सर्वेभ्यो पितृभ्यो नमः। ॐ वासुदेवाय पितृभ्यो नमः। ॐ ऋषिकेशाय पितृभ्यो नमः। ॐ वामनाय पितृभ्यो नमः। ॐ जनातीताय पितृभ्यो नमः। ॐ जनार्दनाय पितृभ्यो नमः। ॐ हरये पितृभ्यो नमः। ॐ कृष्णाय पितृभ्यो नमः। ॐ श्रीवत्साय पितृभ्यो नमः। ॐ गरुणध्वजाय पितृभ्यो नमः। ॐ वराहाय पितृभ्यो नमः। ॐ पुण्डरीकाक्षाय पितृभ्यो नमः। ॐ नृसिंहाय पितृभ्यो नमः। ॐ नरकान्तकाय पितृभ्यो नमः। ॐ अव्यक्ताय पितृभ्यो नमः। ॐ शाश्वताय पितृभ्यो नमः। ॐ विष्णवे नमः पितृभ्यो नमः। ॐ अनन्ताय पितृभ्यो नमः। ॐ अजाय पितृभ्यो नमः। ॐ अव्ययाय पितृभ्यो नमः। ॐ नारायणाय पितृभ्यो नमः। ॐ जगदध्यक्षाय पितृभ्यो नमः। ॐ गोविन्दाय पितृभ्यो नमः। ॐ कीर्तिभाजनाय पितृभ्यो नमः। ॐ गोवर्धनधराय पितृभ्यो नमः। ॐ देवाय पितृभ्यो नमः। ॐ भूधराय पितृभ्यो नमः। ॐ भुवनेश्वराय पितृभ्यो नमः। ॐ वेदवेत्रे पितृभ्यो नमः। ॐ यज्ञपुरुषाय पितृभ्यो नमः। ॐ यज्ञेशाय पितृभ्यो नमः। ॐ यज्ञवाहनाय पितृभ्यो नमः। ॐ चक्रपाणिने पितृभ्यो नमः। ॐ गदापाणिने पितृभ्यो नमः। ॐ शङ्खपाणिने पितृभ्यो नमः। ॐ नरोत्तमाय पितृभ्यो नमः। ॐ वैकुण्ठाय पितृभ्यो नमः। ॐ दुष्टदमनाय पितृभ्यो नमः। ॐ भूगर्भाय पितृभ्यो नमः। ॐ पीतवाससे पितृभ्यो नमः। ॐ त्रिविक्रमाय पितृभ्यो नमः। ॐ त्रिकालज्ञाय पितृभ्यो नमः। ॐ त्रिमूर्तये पितृभ्यो नमः। ॐ नन्दिकेश्वराय पितृभ्यो नमः। ॐ रामाय पितृभ्यो नमः। ॐ हयग्रीवाय पितृभ्यो नमः। ॐ भीमाय पितृभ्यो नमः। ॐ रौद्राय पितृभ्यो नमः। ॐ भवोद्भवाय पितृभ्यो नमः। ॐ लक्ष्मीपतये पितृभ्यो नमः। ॐ योगिने पितृभ्यो नमः। ॐ समस्तपितृदेवताभ्यो नमः। ॐ पितृभ्यो नमः। ॐ अत्रिगोत्रपितृभ्यो नमः। ॐ भारद्वाजगोत्रपितृभ्यो नमः। ॐ गौतमगोत्रपितृभ्यो नमः। ॐ जमदग्निगोत्रपितृभ्यो नमः। ॐ वसिष्ठगोत्रपितृभ्यो नमः। ॐ कश्यपगोत्रपितृभ्यो नमः। ॐ विश्वामित्रगोत्रपितृभ्यो नमः। ॐ अङ्गीरसगोत्रपितृभ्यो नमः। ॐ भृगुगोत्रपितृभ्यो नमः। ॐ पुलस्तिगोत्रपितृभ्यो नमः। ॐ पुलह गोत्रपितृभ्यो नमः। ॐ क्रतुगोत्रपितृभ्यो नमः। ॐ वसिष्ठगोत्रपितृभ्यो नमः। ॐ मरीचिगोत्रपितृभ्यो नमः। ॐ नारदगोत्रपितृभ्यो नमः। ॐ देवर्षिगोत्रपितृभ्यो नमः। ॐ ब्रह्मर्षिगोत्रपितृभ्यो नमः। ॐ राजर्षिगोत्रपितृभ्यो नमः। ॐ पितृदेवताभ्यो नमः। ॐ स्वधा पितृभ्यो नमः। ॐ स्वाहा पितृभ्यो नमः। ॐ नमो भगवते वासुदेवाय पितृभ्यो नमः। ॐ नारायण पितृभ्यो नमः। ॐ गोविन्दाय पितृभ्यो नमः। ॐ विष्णवे पितृभ्यो नमः। ॐ मधुसूदनाय पितृभ्यो नमः। ॐ त्रिविक्रमाय पितृभ्यो नमः। ॐ वामनाय पितृभ्यो नमः। ॐ श्रीधराय पितृभ्यो नमः। ॐ ऋषिकेशाय पितृभ्यो नमः। ॐ पद्मनाभाय पितृभ्यो नमः। ॐ दामोदराय पितृभ्यो नमः। ॐ संकर्षणाय पितृभ्यो नमः। ॐ वासुदेवाय पितृभ्यो नमः। ॐ प्रद्युम्नाय पितृभ्यो नमः। ॐ अनिरुद्धाय पितृभ्यो नमः। ॐ पुरुषोत्तमाय पितृभ्यो नमः। ॐ अधोक्षजाय पितृभ्यो नमः। ॐ नारसिंहाय पितृभ्यो नमः। ॐ अच्युताय पितृभ्यो नमः। ॐ जनार्दनाय पितृभ्यो नमः। ॐ उपेन्द्राय पितृभ्यो नमः। ॐ हराय पितृभ्यो नमः। ॐ कृष्णाय पितृभ्यो नमः। ॐ रामाय पितृभ्यो नमः। ॐ हनुमते पितृभ्यो नमः। ॐ गणेशाय पितृभ्यो नमः। ॐ कार्तिकेयाय पितृभ्यो नमः। ॐ दुर्गायै पितृभ्यो नमः। ॐ सरस्वत्यै पितृभ्यो नमः। ॐ लक्ष्म्यै पितृभ्यो नमः। ॐ कालीयै पितृभ्यो नमः। ॐ अन्नपूर्णादेव्यै पितृभ्यो नमः। ॐ गायत्रीदेव्यै पितृभ्यो नमः। ॐ सावित्र्यै पितृभ्यो नमः। ॐ राधादेव्यै पितृभ्यो नमः। ॐ सर्वेभ्यो पितृभ्यो नमः। ॐ वासुदेवाय पितृभ्यो नमः। ॐ ऋषिकेशाय पितृभ्यो नमः। ॐ वामनाय पितृभ्यो नमः। ॐ जनातीताय पितृभ्यो नमः। ॐ जनार्दनाय पितृभ्यो नमः। ॐ हरये पितृभ्यो नमः। ॐ कृष्णाय पितृभ्यो नमः। ॐ श्रीवत्साय पितृभ्यो नमः। ॐ गरुणध्वजाय पितृभ्यो नमः। ॐ वराहाय पितृभ्यो नमः। ॐ पुण्डरीकाक्षाय पितृभ्यो नमः। ॐ नृसिंहाय पितृभ्यो नमः। ॐ नरकान्तकाय पितृभ्यो नमः। ॐ अव्यक्ताय पितृभ्यो नमः। ॐ शाश्वताय पितृभ्यो नमः। ॐ विष्णवे नमः पितृभ्यो नमः। ॐ अनन्ताय पितृभ्यो नमः। ॐ अजाय पितृभ्यो नमः। ॐ अव्ययाय पितृभ्यो नमः। ॐ नारायणाय पितृभ्यो नमः। ॐ जगदध्यक्षाय पितृभ्यो नमः। ॐ गोविन्दाय पितृभ्यो नमः। ॐ कीर्तिभाजनाय पितृभ्यो नमः। ॐ गोवर्धनधराय पितृभ्यो नमः। ॐ देवाय पितृभ्यो नमः। ॐ भूधराय पितृभ्यो नमः। ॐ भुवनेश्वराय पितृभ्यो नमः। ॐ वेदवेत्रे पितृभ्यो नमः। ॐ यज्ञपुरुषाय पितृभ्यो नमः। ॐ यज्ञेशाय पितृभ्यो नमः। ॐ यज्ञवाहनाय पितृभ्यो नमः। ॐ चक्रपाणिने पितृभ्यो नमः। ॐ गदापाणिने पितृभ्यो नमः। ॐ शङ्खपाणिने पितृभ्यो नमः। ॐ नरोत्तमाय पितृभ्यो नमः। ॐ वैकुण्ठाय पितृभ्यो नमः। ॐ दुष्टदमनाय पितृभ्यो नमः। ॐ भूगर्भाय पितृभ्यो नमः। ॐ पीतवाससे। पितृभ्यो नमः। ॐ त्रिविक्रमाय पितृभ्यो नमः। ॐ त्रिकालज्ञाय पितृभ्यो नमः। ॐ त्रिमूर्तये पितृभ्यो नमः। ॐ नन्दिकेश्वराय पितृभ्यो नमः। ॐ रामाय पितृभ्यो नमः। ॐ हयग्रीवाय पितृभ्यो नमः। ॐ भीमाय पितृभ्यो नमः। ॐ रौद्राय पितृभ्यो नमः। ॐ भवोद्भवाय पितृभ्यो नमः। ॐ लक्ष्मीपतये पितृभ्यो नमः। ॐ योगिने पितृभ्यो नमः। ॐ समस्तपितृदेवताभ्यो नमः। ॐ पितृभ्यो नमः। ॐ अत्रिगोत्रपितृभ्यो नमः। ॐ भारद्वाजगोत्रपितृभ्यो नमः। ॐ गौतमगोत्रपितृभ्यो नमः। ॐ जमदग्निगोत्रपितृभ्यो नमः। ॐ वसिष्ठगोत्रपितृभ्यो नमः। ॐ कश्यपगोत्रपितृभ्यो नमः। ॐ विश्वामित्रगोत्रपितृभ्यो नमः। ॐ अङ्गीरसगोत्रपितृभ्यो नमः। ॐ भृगुगोत्रपितृभ्यो नमः। ॐ पुलस्तिगोत्रपितृभ्यो नमः। ॐ पुलह गोत्रपितृभ्यो नमः। ॐ क्रतुगोत्रपितृभ्यो नमः। ॐ वसिष्ठगोत्रपितृभ्यो नमः। ॐ मरीचिगोत्रपितृभ्यो नमः। ॐ नारदगोत्रपितृभ्यो नमः। ॐ देवर्षिगोत्रपितृभ्यो नमः। ॐ ब्रह्मर्षिगोत्रपितृभ्यो नमः। ॐ राजर्षिगोत्रपितृभ्यो नमः। ॐ पितृदेवताभ्यो नमः। ॐ स्वधापितृभ्यो नमः। ॐ स्वाहा पितृभ्यो नमः। ॐ नमो भगवते वासुदेवाय पितृभ्यो नमः। ॐ नारायण पितृभ्यो नमः। ॐ गोविन्दाय पितृभ्यो नमः। ॐ विष्णवे पितृभ्यो नमः। ॐ मधुसूदनाय पितृभ्यो नमः। ॐ त्रिविक्रमाय पितृभ्यो नमः। ॐ वामनाय पितृभ्यो नमः। ॐ श्रीधराय पितृभ्यो नमः। ॐ ऋषिकेशाय पितृभ्यो नमः। ॐ पद्मनाभाय पितृभ्यो नमः। ॐ दामोदराय पितृभ्यो नमः। ॐ संकर्षणाय पितृभ्यो नमः। ॐ वासुदेवाय पितृभ्यो नमः। ॐ प्रद्युम्नाय पितृभ्यो नमः। ॐ अनिरुद्धाय पितृभ्यो नमः। ॐ पुरुषोत्तमाय पितृभ्यो नमः। ॐ अधोक्षजाय पितृभ्यो नमः। ॐ नारसिंहाय पितृभ्यो नमः। ॐ अच्युताय पितृभ्यो नमः। ॐ जनार्दनाय पितृभ्यो नमः। ॐ उपेन्द्राय पितृभ्यो नमः। ॐ हराय पितृभ्यो नमः। ॐ कृष्णाय पितृभ्यो नमः। ॐ रामाय पितृभ्यो नमः। ॐ हनुमते पितृभ्यो नमः। ॐ गणेशाय पितृभ्यो नमः। ॐ कार्तिकेयाय पितृभ्यो नमः। ॐ दुर्गायै पितृभ्यो नमः। ॐ सरस्वत्यै पितृभ्यो नमः। ॐ लक्ष्म्यै पितृभ्यो नमः। ॐ कालीयै पितृभ्यो नमः। ॐ अन्नपूर्णादेव्यै पितृभ्यो नमः। ॐ गायत्रीदेव्यै पितृभ्यो नमः। ॐ सावित्र्यै पितृभ्यो नमः। ॐ राधादेव्यै पितृभ्यो नमः। ॐ सर्वेभ्यो पितृभ्यो नमः। ॐ वासुदेवाय पितृभ्यो नमः। ॐ ऋषिकेशाय पितृभ्यो नमः। ॐ वामनाय पितृभ्यो नमः। ॐ जनातीताय पितृभ्यो नमः। ॐ जनार्दनाय पितृभ्यो नमः। ॐ हरये पितृभ्यो नमः। ॐ कृष्णाय पितृभ्यो नमः। ॐ श्रीवत्साय पितृभ्यो नमः। ॐ गरुणध्वजाय पितृभ्यो नमः। ॐ वराहाय पितृभ्यो नमः। ॐ पुण्डरीकाक्षाय पितृभ्यो नमः। ॐ नृसिंहाय पितृभ्यो नमः। ॐ नरकान्तकाय पितृभ्यो नमः। ॐ अव्यक्ताय पितृभ्यो नमः। ॐ शाश्वताय पितृभ्यो नमः। ॐ विष्णवे नमः पितृभ्यो नमः। ॐ अनन्ताय पितृभ्यो नमः। ॐ अजाय पितृभ्यो नमः। ॐ अव्ययाय पितृभ्यो नमः। ॐ नारायणाय पितृभ्यो नमः। ॐ जगदध्यक्षाय पितृभ्यो नमः। ॐ गोविन्दाय पितृभ्यो नमः। ॐ कीर्तिभाजनाय पितृभ्यो नमः। ॐ गोवर्धनधराय पितृभ्यो नमः। ॐ देवाय पितृभ्यो नमः। ॐ भूधराय पितृभ्यो नमः। ॐ भुवनेश्वराय पितृभ्यो नमः। ॐ वेदवेत्रे पितृभ्यो नमः। ॐ यज्ञपुरुषाय पितृभ्यो नमः। ॐ यज्ञेशाय पितृभ्यो नमः। ॐ यज्ञवाहनाय पितृभ्यो नमः। ॐ चक्रपाणिने पितृभ्यो नमः। ॐ गदापाणिने पितृभ्यो नमः। ॐ शङ्खपाणिने पितृभ्यो नमः। ॐ नरोत्तमाय पितृभ्यो नमः। ॐ वैकुण्ठाय पितृभ्यो नमः। ॐ दुष्टदमनाय पितृभ्यो नमः। ॐ भूगर्भाय पितृभ्यो नमः। ॐ पीतवाससे पितृभ्यो नमः। ॐ त्रिविक्रमाय पितृभ्यो नमः। ॐ त्रिकालज्ञाय पितृभ्यो नमः। ॐ त्रिमूर्तये पितृभ्यो नमः। ॐ नन्दिकेश्वराय पितृभ्यो नमः। ॐ रामाय पितृभ्यो नमः। ॐ हयग्रीवाय पितृभ्यो नमः। ॐ भीमाय पितृभ्यो नमः। ॐ रौद्राय पितृभ्यो नमः। ॐ भवोद्भवाय पितृभ्यो नमः। ॐ लक्ष्मीपतये पितृभ्यो नमः। ॐ योगिने पितृभ्यो नमः। ॐ समस्तपितृदेवताभ्यो नमः। ॐ पितृभ्यो नमः। ॐ अत्रिगोत्रपितृभ्यो नमः। ॐ भारद्वाजगोत्रपितृभ्यो नमः। ॐ गौतमगोत्रपितृभ्यो नमः। ॐ जमदग्निगोत्रपितृभ्यो नमः। ॐ वसिष्ठगोत्रपितृभ्यो नमः। ॐ कश्यपगोत्रपितृभ्यो नमः। ॐ विश्वामित्रगोत्रपितृभ्यो नमः। ॐ अङ्गीरसगोत्रपितृभ्यो नमः। ॐ भृगुगोत्रपितृभ्यो नमः। ॐ पुलस्तिगोत्रपितृभ्यो नमः। ॐ पुलह गोत्रपितृभ्यो नमः। ॐ क्रतुगोत्रपितृभ्यो नमः। ॐ वसिष्ठगोत्रपितृभ्यो नमः। ॐ मरीचिगोत्रपितृभ्यो नमः। ॐ नारदगोत्रपितृभ्यो नमः। ॐ देवर्षिगोत्रपितृभ्यो नमः। ॐ ब्रह्मर्षिगोत्रपितृभ्यो नमः। ॐ राजर्षिगोत्रपितृभ्यो नमः। ॐ पितृदेवताभ्यो नमः। ॐ स्वधापितृभ्यो नमः। ॐ स्वाहा पितृभ्यो नमः। ॐ नमो भगवते वासुदेवाय पितृभ्यो नमः। ॐ नारायण पितृभ्यो नमः। ॐ गोविन्दाय पितृभ्यो नमः। ॐ विष्णवे पितृभ्यो नमः। ॐ मधुसूदनाय पितृभ्यो नमः। ॐ त्रिविक्रमाय पितृभ्यो नमः। ॐ वामनाय पितृभ्यो नमः। ॐ श्रीधराय पितृभ्यो नमः। ॐ ऋषिकेशाय पितृभ्यो नमः। ॐ पद्मनाभाय पितृभ्यो नमः। ॐ दामोदराय पितृभ्यो नमः। ॐ संकर्षणाय पितृभ्यो नमः। ॐ वासुदेवाय पितृभ्यो नमः। ॐ प्रद्युम्नाय पितृभ्यो नमः। ॐ अनिरुद्धाय पितृभ्यो नमः। ॐ पुरुषोत्तमाय पितृभ्यो नमः। ॐ अधोक्षजाय पितृभ्यो नमः। ॐ नारसिंहाय पितृभ्यो नमः। ॐ अच्युताय पितृभ्यो नमः। ॐ जनार्दनाय पितृभ्यो नमः। ॐ उपेन्द्राय पितृभ्यो नमः। ॐ हराय पितृभ्यो नमः। ॐ कृष्णाय पितृभ्यो नमः। ॐ रामाय पितृभ्यो नमः। ॐ हनुमते पितृभ्यो नमः। ॐ गणेशाय पितृभ्यो नमः। ॐ कार्तिकेयाय पितृभ्यो नमः। ॐ दुर्गायै पितृभ्यो नमः। ॐ सरस्वत्यै पितृभ्यो नमः। ॐ लक्ष्म्यै पितृभ्यो नमः। ॐ कालीयै पितृभ्यो नमः। ॐ अन्नपूर्णादेव्यै पितृभ्यो नमः। ॐ गायत्रीदेव्यै पितृभ्यो नमः। ॐ सावित्र्यै पितृभ्यो नमः। ॐ राधादेव्यै पितृभ्यो नमः। ॐ सर्वेभ्यो पितृभ्यो नमः। ॐ वासुदेवाय पितृभ्यो नमः। ॐ ऋषिकेशाय पितृभ्यो नमः। ॐ वामनाय पितृभ्यो नमः। ॐ जनातीताय पितृभ्यो नमः। ॐ जनार्दनाय पितृभ्यो नमः। ॐ हरये पितृभ्यो नमः। ॐ कृष्णाय पितृभ्यो नमः। ॐ श्रीवत्साय पितृभ्यो नमः। ॐ गरुणध्वजाय पितृभ्यो नमः। ॐ वराहाय पितृभ्यो नमः। ॐ पुण्डरीकाक्षाय पितृभ्यो नमः। ॐ नृसिंहाय पितृभ्यो नमः। ॐ नरकान्तकाय पितृभ्यो नमः। ॐ अव्यक्ताय पितृभ्यो नमः। ॐ शाश्वताय पितृभ्यो नमः। ॐ विष्णवे नमः पितृभ्यो नमः। ॐ अनन्ताय पितृभ्यो नमः। ॐ अजाय पितृभ्यो नमः। ॐ अव्ययाय पितृभ्यो नमः। ॐ नारायणाय पितृभ्यो नमः। ॐ जगदध्यक्षाय पितृभ्यो नमः। ॐ गोविन्दाय पितृभ्यो नमः। ॐ कीर्तिभाजनाय पितृभ्यो नमः। ॐ गोवर्धनधराय पितृभ्यो नमः। ॐ देवाय पितृभ्यो नमः। ॐ भूधराय पितृभ्यो नमः। ॐ भुवनेश्वराय पितृभ्यो नमः। ॐ वेदवेत्रे पितृभ्यो नमः। ॐ यज्ञपुरुषाय पितृभ्यो नमः। ॐ यज्ञेशाय पितृभ्यो नमः। ॐ यज्ञवाहनाय पितृभ्यो नमः। ॐ चक्रपाणिने पितृभ्यो नमः। ॐ गदापाणिने पितृभ्यो नमः। ॐ शङ्खपाणिने पितृभ्यो नमः। ॐ नरोत्तमाय पितृभ्यो नमः। ॐ वैकुण्ठाय पितृभ्यो नमः। ॐ दुष्टदमनाय पितृभ्यो नमः। ॐ भूगर्भाय पितृभ्यो नमः। ॐ पीतवाससे पितृभ्यो नमः। ॐ त्रिविक्रमाय पितृभ्यो नमः। ॐ त्रिकालज्ञाय पितृभ्यो नमः। ॐ त्रिमूर्तये पितृभ्यो नमः। ॐ नन्दिकेश्वराय पितृभ्यो नमः। ॐ रामाय पितृभ्यो नमः। ॐ हयग्रीवाय पितृभ्यो नमः। ॐ भीमाय पितृभ्यो नमः। ॐ रौद्राय पितृभ्यो नमः। ॐ भवोद्भवाय पितृभ्यो नमः। ॐ लक्ष्मीपतये पितृभ्यो नमः। ॐ योगिने पितृभ्यो नमः। ॐ समस्त पितृदेवताभ्यो नमः। ॐ पितृभ्यो नमः। ॐ अत्रिगोत्रपितृभ्यो नमः। ॐ भारद्वाजगोत्रपितृभ्यो नमः। ॐ गौतमगोत्रपितृभ्यो नमः। ॐ जमदग्निगोत्रपितृभ्यो नमः। ॐ वसिष्ठगोत्रपितृभ्यो नमः। ॐ कश्यपगोत्रपितृभ्यो नमः। ॐ विश्वामित्रगोत्रपितृभ्यो नमः। ॐ अङ्गीरसगोत्रपितृभ्यो नमः। ॐ भृगुगोत्रपितृभ्यो नमः। ॐ पुलस्तिगोत्रपितृभ्यो नमः। ॐ पुलहगोत्रपितृभ्यो नमः। ॐ क्रतुगोत्रपितृभ्यो नमः। ॐ वसिष्ठगोत्रपितृभ्यो नमः। ॐ मरीचिगोत्रपितृभ्यो नमः। ॐ नारदगोत्रपितृभ्यो नमः। ॐ देवर्षिगोत्रपितृभ्यो नमः। ॐ ब्रह्मर्षिगोत्रपितृभ्यो नमः। ॐ राजर्षिगोत्रपितृभ्यो नमः। ॐ पितृदेवताभ्यो नमः। ॐ स्वधा पितृभ्यो नमः। ॐ स्वाहा पितृभ्यो नमः। ॐ नमो भगवते वासुदेवाय पितृभ्यो नमः। ॐ नारायण पितृभ्यो नमः। ॐ गोविन्दाय पितृभ्यो नमः। ॐ विष्णवे पितृभ्यो नमः। ॐ मधुसूदनाय पितृभ्यो नमः। ॐ त्रिविक्रमाय पितृभ्यो नमः। ॐ वामनाय पितृभ्यो नमः। ॐ श्रीधराय पितृभ्यो नमः। ॐ ऋषिकेशाय पितृभ्यो नमः। ॐ पद्मनाभाय पितृभ्यो नमः। ॐ दामोदराय पितृभ्यो नमः। ॐ संकर्षणाय पितृभ्यो नमः। ॐ वासुदेवाय पितृभ्यो नमः। ॐ प्रद्युम्नाय पितृभ्यो नमः। ॐ अनिरुद्धाय पितृभ्यो नमः। ॐ पुरुषोत्तमाय पितृभ्यो नमः। ॐ अधोक्षजाय पितृभ्यो नमः। ॐ नारसिंहाय पितृभ्यो नमः। ॐ अच्युताय पितृभ्यो नमः। ॐ जनार्दनाय पितृभ्यो नमः। ॐ उपेन्द्राय पितृभ्यो नमः। ॐ हराय पितृभ्यो नमः। ॐ कृष्णाय पितृभ्यो नमः। ॐ रामाय पितृभ्यो नमः। ॐ हनुमते पितृभ्यो नमः। ॐ गणेशाय पितृभ्यो नमः। ॐ कार्तिकेयाय पितृभ्यो नमः। ॐ दुर्गायै पितृभ्यो नमः। ॐ सरस्वत्यै पितृभ्यो नमः। ॐ लक्ष्म्यै पितृभ्यो नमः। ॐ कालीयै पितृभ्यो नमः। ॐ अन्नपूर्णादेव्यै पितृभ्यो नमः। ॐ गायत्रीदेव्यै पितृभ्यो नमः। ॐ सावित्र्यै पितृभ्यो नमः। ॐ राधादेव्यै पितृभ्यो नमः। ॐ सर्वेभ्यो पितृभ्यो नमः। ॐ वासुदेवाय पितृभ्यो नमः। ॐ ऋषिकेशाय पितृभ्यो नमः। ॐ वामनाय पितृभ्यो नमः। ॐ जनातीताय पितृभ्यो नमः। ॐ जनार्दनाय पितृभ्यो नमः। ॐ हरये पितृभ्यो नमः। ॐ कृष्णाय पितृभ्यो नमः। ॐ श्रीवत्साय पितृभ्यो नमः। ॐ गरुणध्वजाय पितृभ्यो नमः। ॐ वराहाय पितृभ्यो नमः। ॐ ॐ पुण्डरीकाक्षाय पितृभ्यो नमः। ॐ नरसिंहाय पितृभ्यो नमः। ॐ नरकान्तकाय पितृभ्यो नमः। ॐ अव्यक्ताय पितृभ्यो नमः। ॐ शाश्वताय पितृभ्यो नमः। ॐ विष्णवे नमः पितृभ्यो नमः। ॐ अनन्ताय पितृभ्यो नमः। ॐ अजाय पितृभ्यो नमः। ॐ अव्ययाय पितृभ्यो नमः। ॐ नारायणाय पितृभ्यो नमः। ॐ जगदध्यक्षाय पितृभ्यो नमः। ॐ गोविन्दाय पितृभ्यो नमः। ॐ कीर्तिभाजनाय पितृभ्यो नमः। ॐ गोवर्धनधराय पितृभ्यो नमः। ॐ देवाय पितृभ्यो नमः। ॐ भूधराय पितृभ्यो नमः। ॐ भुवनेश्वराय पितृभ्यो नमः। ॐ वेदवेत्रे पितृभ्यो नमः। ॐ यज्ञपुरुषाय पितृभ्यो नमः। ॐ यज्ञेशाय पितृभ्यो नमः। ॐ यज्ञवाहनाय पितृभ्यो नमः। ॐ चक्रपाणिने पितृभ्यो नमः। ॐ गदापाणिने पितृभ्यो नमः। ॐ संघपाणिने पितृभ्यो नमः। ॐ नरोत्तमाय पितृभ्यो नमः। ॐ वैकुण्ठाय पितृभ्यो नमः। ॐ दुष्टदमनाय पितृभ्यो नमः। ॐ भूगर्भाय पितृभ्यो नमः। ॐ पीतवाससे पितृभ्यो नमः। ॐ त्रिविक्रमाय पितृभ्यो नमः। ॐ त्रिकालज्ञाय पितृभ्यो नमः। ॐ त्रिमूर्तये पितृभ्यो नमः। ॐ नन्दिकेश्वराय पितृभ्यो नमः। ॐ रामाय पितृभ्यो नमः। ॐ हयग्रीवाय पितृभ्यो नमः। ॐ भीमाय पितृभ्यो नमः। ॐ रौद्राय पितृभ्यो नमः। ॐ भवोद्भवाय पितृभ्यो नमः। ॐ लक्ष्मीपतये पितृभ्यो नमः। ॐ योगिने पितृभ्यो नमः। ॐ समस्तपितृदेवताभ्यो नमः। ॐ पितृभ्यो नमः। ॐ अत्रिगोत्रपितृभ्यो नमः। ॐ भारद्वाजगोत्रपितृभ्यो नमः। ॐ गौतमगोत्रपितृभ्यो नमः। ॐ जमदग्निगोत्रपितृभ्यो नमः। ॐ वसिष्ठगोत्रपितृभ्यो नमः। ॐ कश्यपगोत्रपितृभ्यो नमः। ॐ विश्वामित्रगोत्रपितृभ्यो नमः। ॐ अङ्गीरसगोत्रपितृभ्यो नमः। ॐ भृगुगोत्रपितृभ्यो नमः। ॐ पुलस्तिगोत्रपितृभ्यो नमः। ॐ पुलहगोत्रपितृभ्यो नमः। ॐ क्रतुगोत्रपितृभ्यो नमः। ॐ वसिष्ठगोत्रपितृभ्यो नमः। ॐ मरीचिगोत्रपितृभ्यो नमः। ॐ नारदगोत्रपितृभ्यो नमः। ॐ देवर्षिगोत्रपितृभ्यो नमः। ॐ ब्रह्मर्षिगोत्रपितृभ्यो नमः। ॐ राजर्षिगोत्रपितृभ्यो नमः। ॐ पितृदेवताभ्यो नमः। ॐ स्वधा पितृभ्यो नमः। ॐ स्वाहा पितृभ्यो नमः। ॐ नमो भगवते वासुदेवाय पितृभ्यो नमः। ॐ नारायण पितृभ्यो नमः। ॐ गोविन्दाय पितृभ्यो नमः। ॐ विष्णवे पितृभ्यो नमः। ॐ मधुसूदनाय पितृभ्यो नमः। ॐ त्रिविक्रमाय पितृभ्यो नमः। ॐ वामनाय पितृभ्यो नमः। ॐ श्रीधराय पितृभ्यो नमः। ॐ ऋषिकेशाय पितृभ्यो नमः। ॐ पद्मनाभाय पितृभ्यो नमः। ॐ दामोदराय पितृभ्यो नमः। ॐ संकर्षणाय पितृभ्यो नमः। ॐ वासुदेवाय पितृभ्यो नमः। ॐ प्रद्युम्नाय पितृभ्यो नमः। ॐ अनिरुद्धाय पितृभ्यो नमः। ॐ पुरुषोत्तमाय पितृभ्यो नमः। ॐ अधोक्षजाय पितृभ्यो नमः। ॐ नारसिंहाय पितृभ्यो नमः। ॐ अच्युताय पितृभ्यो नमः। ॐ जनार्दनाय पितृभ्यो नमः। ॐ उपेन्द्राय पितृभ्यो नमः। ॐ हराय पितृभ्यो नमः। ॐ कृष्णाय पितृभ्यो नमः। ॐ रामाय पितृभ्यो नमः। ॐ हनुमते पितृभ्यो नमः। ॐ गणेशाय पितृभ्यो नमः। ॐ कार्तिकेयाय पितृभ्यो नमः। ॐ दुर्गायै पितृभ्यो नमः। ॐ सरस्वत्यै पितृभ्यो नमः। ॐ लक्ष्म्यै पितृभ्यो नमः। ॐ कालीयै पितृभ्यो नमः। ॐ अन्नपूर्णादेव्यै पितृभ्यो नमः। ॐ गायत्रीदेव्यै पितृभ्यो नमः। ॐ सावित्र्यै पितृभ्यो नमः। ॐ राधादेव्यै पितृभ्यो नमः। ॐ सर्वेभ्यो पितृभ्यो नमः। ॐ वासुदेवाय पितृभ्यो नमः। ॐ ऋषिकेशाय पितृभ्यो नमः। ॐ वामनाय पितृभ्यो नमः। ॐ जनातीताय पितृभ्यो नमः। ॐ जनार्दनाय रामाय पितृभ्यो नमः। ॐ हरये पितृभ्यो नमः। ॐ कृष्णाय पितृभ्यो नमः। ॐ श्रीवत्साय पितृभ्यो नमः। ॐ गरुणध्वजाय पितृभ्यो नमः। ॐ वराहाय पितृभ्यो नमः। ॐ पुण्डरीकाक्षाय पितृभ्यो नमः। ॐ नृसिंहाय पितृभ्यो नमः। ॐ नरकान्तकाय पितृभ्यो नमः। ॐ अव्यक्ताय पितृभ्यो नमः। ॐ शाश्वताय पितृभ्यो नमः। ॐ विष्णवे नमः पितृभ्यो नमः। ॐ अनन्ताय पितृभ्यो नमः। ॐ अजाय पितृभ्यो नमः। ॐ अव्ययाय पितृभ्यो नमः। ॐ नारायणाय पितृभ्यो नमः। ॐ जगदध्यक्षाय पितृभ्यो नमः। ॐ गोविन्दाय पितृभ्यो नमः। ॐ कीर्तिभाजनाय पितृभ्यो नमः। ॐ गोवर्धनधराय पितृभ्यो नमः। ॐ देवाय पितृभ्यो नमः। ॐ भूधराय पितृभ्यो नमः। ॐ भुवनेश्वराय पितृभ्यो नमः। ॐ वेदवेत्रे पितृभ्यो नमः। ॐ यज्ञपुरुषाय पितृभ्यो नमः। ॐ यज्ञेशाय पितृभ्यो नमः। ॐ यज्ञवाहनाय पितृभ्यो नमः। ॐ चक्रपाणिने पितृभ्यो नमः। ॐ गदापाणिने पितृभ्यो नमः। ॐ शङ्खपाणिने पितृभ्यो नमः। ॐ नरोत्तमाय पितृभ्यो नमः। ॐ वैकुण्ठाय पितृभ्यो नमः। ॐ दुष्टदमनाय पितृभ्यो नमः। ॐ भूगर्भाय पितृभ्यो नमः। ॐ पीतवाससे पितृभ्यो नमः। ॐ त्रिविक्रमाय पितृभ्यो नमः। ॐ त्रिकालज्ञाय पितृभ्यो नमः। ॐ त्रिमूर्तये पितृभ्यो नमः। ॐ नन्दिकेश्वराय पितृभ्यो नमः। ॐ रामाय पितृभ्यो नमः। ॐ हयग्रीवाय पितृभ्यो नमः। ॐ भीमाय पितृभ्यो नमः। ॐ रौद्राय पितृभ्यो नमः। ॐ भवोद्भवाय पितृभ्यो नमः। ॐ लक्ष्मीपतये पितृभ्यो नमः। ॐ योगिने पितृभ्यो नमः। ॐ समस्तपितृदेवताभ्यो नमः। ॐ पितृभ्यो नमः। ॐ अत्रिगोत्रपितृभ्यो नमः। ॐ भारद्वाजगोत्रपितृभ्यो नमः। ॐ गौतमगोत्रपितृभ्यो नमः। ॐ जमदग्निगोत्रपितृभ्यो नमः। ॐ वसिष्ठगोत्रपितृभ्यो नमः। ॐ कश्यपगोत्रपितृभ्यो नमः। ॐ विश्वामित्रगोत्रपितृभ्यो नमः। ॐ अङ्गीरसगोत्रपितृभ्यो नमः। ॐ भृगुगोत्रपितृभ्यो नमः। ॐ पुलस्तिगोत्रपितृभ्यो नमः। ॐ पुलहगोत्रपितृभ्यो नमः। ॐ क्रतुगोत्रपितृभ्यो नमः। ॐ वसिष्ठगोत्रपितृभ्यो नमः। ॐ मरीचिगोत्रपितृभ्यो नमः। ॐ नारदगोत्रपितृभ्यो नमः। ॐ देवर्षिगोत्रपितृभ्यो नमः। ॐ ब्रह्मर्षिगोत्रपितृभ्यो नमः। ॐ राजर्षिगोत्रपितृभ्यो नमः। ॐ पितृदेवताभ्यो नमः। ॐ स्वधा पितृभ्यो नमः। ॐ स्वाहा पितृभ्यो नमः। ॐ नमो भगवते वासुदेवाय पितृभ्यो नमः। ॐ नारायण पितृभ्यो नमः। ॐ गोविन्दाय पितृभ्यो नमः। ॐ विष्णवे पितृभ्यो नमः। ॐ मधुसूदनाय पितृभ्यो नमः। ॐ त्रिविक्रमाय पितृभ्यो नमः। ॐ वामनाय पितृभ्यो नमः। ॐ श्रीधराय पितृभ्यो नमः। ॐ ऋषिकेशाय पितृभ्यो नमः। ॐ पद्मनाभाय पितृभ्यो नमः। ॐ दामोदराय पितृभ्यो नमः। ॐ संकर्षणाय पितृभ्यो नमः। ॐ वासुदेवाय पितृभ्यो नमः। ॐ प्रद्युम्नाय पितृभ्यो नमः। ॐ अनिरुद्धाय पितृभ्यो नमः। ॐ पुरुषोत्तमाय पितृभ्यो नमः। ॐ अधोक्षजाय पितृभ्यो नमः। ॐ नारसिंहाय पितृभ्यो नमः। ॐ अच्युताय पितृभ्यो नमः। ॐ जनार्दनाय पितृभ्यो नमः। ॐ उपेन्द्राय पितृभ्यो नमः। ॐ हराय पितृभ्यो नमः। ॐ कृष्णाय पितृभ्यो नमः। ॐ रामाय पितृभ्यो नमः। ॐ हनुमते पितृभ्यो नमः। ॐ गणेशाय पितृभ्यो नमः। ॐ कार्तिकेयाय पितृभ्यो नमः। ॐ दुर्गायै पितृभ्यो नमः। ॐ सरस्वत्यै पितृभ्यो नमः। ॐ लक्ष्म्यै पितृभ्यो नमः। ॐ कालीयै पितृभ्यो नमः। ॐ अन्नपूर्णादेव्यै पितृभ्यो नमः। ॐ गायत्रीदेव्यै पितृभ्यो नमः। ॐ सावित्र्यै पितृभ्यो नमः। ॐ राधादेव्यै पितृभ्यो नमः। ॐ सर्वेभ्यो पितृभ्यो नमः। ॐ वासुदेवाय पितृभ्यो नमः। ॐ ऋषिकेशाय पितृभ्यो नमः। ॐ वामनाय पितृभ्यो नमः। ॐ जनातीताय पितृभ्यो नमः। ॐ जनार्दनाय पितृभ्यो नमः। ॐ हरये पितृभ्यो नमः। ॐ कृष्णाय पितृभ्यो नमः। ॐ श्रीवत्साय पितृभ्यो नमः। ॐ गरुणध्वजाय पितृभ्यो नमः। ॐ वराहाय पितृभ्यो नमः। ॐ पुण्डरीकाक्षाय पितृभ्यो नमः। ॐ नृसिंहाय पितृभ्यो नमः। ॐ नरकान्तकाय पितृभ्यो नमः। ॐ अव्यक्ताय पितृभ्यो नमः। ॐ शाश्वताय पितृभ्यो नमः। ॐ विष्णवे नमः पितृभ्यो नमः। ॐ अनन्ताय पितृभ्यो नमः। ॐ अजाय पितृभ्यो नमः। ॐ अव्ययाय पितृभ्यो नमः। ॐ नारायणाय पितृभ्यो नमः। ॐ जगदध्यक्षाय पितृभ्यो नमः। ॐ गोविन्दाय पितृभ्यो नमः। ॐ कीर्तिभाजनाय पितृभ्यो नमः। ॐ गोवर्धनधराय पितृभ्यो नमः। ॐ देवाय पितृभ्यो नमः। ॐ भूधराय पितृभ्यो नमः। ॐ भुवनेश्वराय पितृभ्यो नमः। ॐ वेदवेत्रे पितृभ्यो नमः। ॐ यज्ञपुरुषाय पितृभ्यो नमः। ॐ यज्ञेशाय पितृभ्यो नमः। ॐ यज्ञवाहनाय पितृभ्यो नमः। ॐ चक्रपाणिने पितृभ्यो नमः। ॐ गदापाणिने पितृभ्यो नमः। ॐ शङ्खपाणिने पितृभ्यो नमः। ॐ नरोत्तमाय पितृभ्यो नमः। ॐ वैकुण्ठाय पितृभ्यो नमः। ॐ दुष्टदमनाय पितृभ्यो नमः। ॐ भूगर्भाय पितृभ्यो नमः। ॐ पीतवाससे पितृभ्यो नमः। ॐ त्रिविक्रमाय पितृभ्यो नमः। ॐ त्रिकालज्ञाय पितृभ्यो नमः। ॐ त्रिमूर्तये पितृभ्यो नमः। ॐ नन्दिकेश्वराय पितृभ्यो नमः। ॐ रामाय पितृभ्यो नमः। ॐ हयग्रीवाय पितृभ्यो नमः। ॐ भीमाय पितृभ्यो नमः। ॐ रौद्राय पितृभ्यो नमः। ॐ भवोद्भवाय पितृभ्यो नमः। ॐ लक्ष्मीपतये पितृभ्यो नमः। ॐ योगिने पितृभ्यो नमः। ॐ समस्तपितृदेवताभ्यो नमः। ॐ पितृभ्यो नमः। ॐ अत्रिगोत्रपितृभ्यो नमः। ॐ भारद्वाजगोत्रपितृभ्यो नमः। ॐ गौतमगोत्रपितृभ्यो नमः। ॐ जमदग्निगोत्रपितृभ्यो नमः। ॐ वसिष्ठगोत्रपितृभ्यो नमः। ॐ कश्यपगोत्रपितृभ्यो नमः। ॐ विश्वामित्रगोत्रपितृभ्यो नमः। ॐ अङ्गीरसगोत्रपितृभ्यो नमः। ॐ भृगुगोत्रपितृभ्यो नमः। ॐ पुलस्तिगोत्रपितृभ्यो नमः। ॐ पुलहगोत्रपितृभ्यो नमः। ॐ क्रतुगोत्रपितृभ्यो नमः। ॐ वसिष्ठगोत्रपितृभ्यो नमः। ॐ मरीचिगोत्रपितृभ्यो नमः। ॐ नारदगोत्रपितृभ्यो नमः। ॐ देवर्षिगोत्रपितृभ्यो नमः। ॐ ब्रह्मर्षिगोत्रपितृभ्यो नमः। ॐ राजर्षिगोत्रपितृभ्यो नमः। ॐ पितृदेवताभ्यो नमः। ॐ स्वधापितृभ्यो नमः। ॐ स्वाहा पितृभ्यो नमः। ॐ नमो भगवते वासुदेवाय पितृभ्यो नमः। ॐ नारायण पितृभ्यो नमः। ॐ गोविन्दाय पितृभ्यो नमः। ॐ विष्णवे पितृभ्यो नमः। ॐ मधुसूदनाय पितृभ्यो नमः। ॐ त्रिविक्रमाय पितृभ्यो नमः। ॐ वामनाय पितृभ्यो नमः। ॐ श्रीधराय पितृभ्यो नमः। ॐ ऋषिकेशाय पितृभ्यो नमः। ॐ पद्मनाभाय पितृभ्यो नमः। ॐ दामोदराय पितृभ्यो नमः। ॐ संकर्षणाय पितृभ्यो नमः। ॐ वासुदेवाय पितृभ्यो नमः। ॐ प्रद्युम्नाय पितृभ्यो नमः। ॐ अनिरुद्धाय पितृभ्यो नमः। ॐ पुरुषोत्तमाय पितृभ्यो नमः। ॐ अधोक्षजाय पितृभ्यो नमः। ॐ नारसिंहाय पितृभ्यो नमः। ॐ अच्युताय पितृभ्यो नमः। ॐ जनार्दनाय पितृभ्यो नमः। ॐ उपेन्द्राय पितृभ्यो नमः। ॐ हराय पितृभ्यो नमः। ॐ कृष्णाय पितृभ्यो नमः। ॐ रामाय पितृभ्यो नमः। ॐ हनुमते पितृभ्यो पितृभ्यो नमः। ॐ गणेशाय पितृभ्यो नमः। ॐ कार्तिकेयाय पितृभ्यो नमः। ॐ दुर्गायै पितृभ्यो नमः। ॐ सरस्वत्यै पितृभ्यो नमः। ॐ लक्ष्म्यै पितृभ्यो नमः। ॐ कालीयै पितृभ्यो नमः। ॐ अन्नपूर्णादेव्यै पितृभ्यो नमः। ॐ गायत्रीदेव्यै पितृभ्यो नमः। ॐ सावित्र्यै पितृभ्यो नमः। ॐ राधादेव्यै पितृभ्यो नमः। ॐ सर्वेभ्यो पितृभ्यो नमः। ॐ वासुदेवाय पितृभ्यो नमः। ॐ ऋषिकेशाय पितृभ्यो नमः। ॐ वामनाय पितृभ्यो नमः। ॐ जनातीताय पितृभ्यो नमः। ॐ जनार्दनाय पितृभ्यो नमः। ॐ हरये पितृभ्यो नमः। ॐ कृष्णाय पितृभ्यो नमः। ॐ श्रीवत्साय पितृभ्यो नमः। ॐ गरुणध्वजाय पितृभ्यो नमः। ॐ वराहाय पितृभ्यो नमः। ॐ पुण्डरीकाक्षाय पितृभ्यो नमः। ॐ नृसिंहाय पितृभ्यो नमः। ॐ नरकान्तकाय पितृभ्यो नमः। ॐ अव्यक्ताय पितृभ्यो नमः। ॐ शाश्वताय पितृभ्यो नमः। ॐ विष्णवे नमः पितृभ्यो नमः। ॐ अनन्ताय पितृभ्यो नमः। ॐ अजाय पितृभ्यो नमः। ॐ अव्ययाय पितृभ्यो नमः। ॐ नारायणाय पितृभ्यो नमः। ॐ जगदध्यक्षाय पितृभ्यो नमः। ॐ गोविन्दाय पितृभ्यो नमः। ॐ कीर्तिभाजनाय पितृभ्यो नमः। ॐ गोवर्धनधराय पितृभ्यो नमः। ॐ देवाय पितृभ्यो नमः। ॐ भूधराय पितृभ्यो नमः। ॐ भुवनेश्वराय पितृभ्यो नमः। ॐ वेदवेत्रे पितृभ्यो नमः। ॐ यज्ञपुरुषाय पितृभ्यो नमः। ॐ यज्ञेशाय पितृभ्यो नमः। ॐ यज्ञवाहनाय पितृभ्यो नमः। ॐ चक्रपाणिने पितृभ्यो नमः। ॐ गदापाणिने पितृभ्यो नमः। ॐ शङ्खपाणिने पितृभ्यो नमः। ॐ नरोत्तमाय पितृभ्यो नमः। ॐ वैकुण्ठाय पितृभ्यो नमः। ॐ दुष्टदमनाय पितृभ्यो नमः। ॐ भूगर्भाय पितृभ्यो नमः। ॐ पीतवाससे पितृभ्यो नमः। ॐ त्रिविक्रमाय पितृभ्यो नमः। ॐ त्रिकालज्ञाय पितृभ्यो नमः। ॐ त्रिमूर्तये पितृभ्यो नमः। ॐ नन्दिकेश्वराय पितृभ्यो नमः। ॐ रामाय पितृभ्यो नमः। ॐ हयग्रीवाय पितृभ्यो नमः। ॐ भीमाय पितृभ्यो नमः। ॐ रौद्राय पितृभ्यो नमः। ॐ भवोद्भवाय पितृभ्यो नमः। ॐ लक्ष्मीपतये पितृभ्यो नमः। ॐ योगिने पितृभ्यो नमः। ॐ समस्तपितृदेवताभ्यो नमः।